कल्याण निधये निधेयर्थिनां श्रीवेंकट निवासाय श्रीनिवासाय मंगल नमस्सभाये। अद्य वयं महामहोपाध्याय श्री पट्टाभिरामशास्त्री व्याख्यानमालायाः षष्ठे कुसुमे नाम षष्ठे व्याख्याने व्याख्यान कार्यक्रमे वयं समुपस्थिताः स्मः। अद्य स्वामीनारायण दर्शन विमर्शः इति विषये व्याख्यानमत्र भविष्यति। तत्र आदौ अहम् अस्माकं विश्वविद्यालयस्य शैक्षणिक संकाय प्रमुखान् आचार्यान् श्रीपादभट्टवर्यान् सम्प्रार्थये मुख्यातिथीन् कृपया वेदिकां तान् आह्वयन्तु, स्वयं च आगत्य आसनमलं कुर्वन्तु। स्वामिनः कृपया गुरुपदासजी महाराजाः कृपया वेदिकाम् आगत्य आसनमलं कुर्वन्तु इति प्रार्थये। तेषाम् अद्य विशिष्टव्याख्यानं भविष्यति। एवमेव स्वामिनः प्रभुचरणदास महाराज महोदयाः अपि कृपया वेदिकाम् आगत्य आसनम् अलङ्कुर्वन्तु प्रार्थये। अस्मद्विश्वविद्यालयस्य आचार्याः राघवन्वर्याः कृपया आगत्य वेदिकायाम् आसनम् अलङ्कुर्वन्तु इति सम्प्रार्थ्यते। स्वामिनारायणकार्यक्रमस्य आचार्याः अत्र संयोजकाः भवन्ति। कार्यक्रमस्य आदौ वैदिकं मङ्गलं करोति आचार्यः दुर्गाशरणरथमहोदयः वेदभाष्यविभागस्य अध्यक्षः। श्रीगुरुभ्यो नमः। हरिः ॐ। पावकानः सरस्वती वाजेभिर्वाजिनीवती यद्नं वष्टुधियावसुः प्रणो यच्छत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी ददातु नः अर्यमणं बृहस्पतिमिन्द्रं दानाय चोदया वाचं विष्णुज्ञो सरस्वतीज्ञो सवितारं च वाजिनम् विश्वानि देवसवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव पुनस्तवादित्या रुद्रावसौ वस्समिन्धतां पुनर्ब्रह्माणो वसुनीथयज्ञैः घृतेन तु वन्तन्वं वर्धयस्व सत्याः सन्तु यजमानस्य कामाः स्वाहा। हरिः ॐ। आचार्याय दुर्गाशरणरथमहोदयाय धन्यवादाः। अधुना अस्य कार्यक्रमस्य मुख्यवक्तारः मुख्यातिथयः एवमेव अस्माकं शैक्षणिकसङ्कायप्रमुखाः आचार्याः सर्वानपि अहं सप्रश्रयं प्रार्थये दीपप्रज्वालनेन कार्यक्रमस्य उद्घाटनं कुर्वन्।
पुष्पार्चनं कुर्वन्तु इति अन्यान् प्रार्थये। भ्यः धन्यवादाः। जानन्ति एव तत्र भवन्तः यत् अस्माकं राष्ट्रीयसंस्कृतविश्वविद्यालयेन प्रतिवर्षं महामहोपाध्यायश्रीपट्टाभिरामशास्त्रीव्याख्यानमाला विविधेषु शास्त्रेषु व्याख्यानमाला अस्यां व्याख्यानमालायां विविधेषु शास्त्रेषु विषयान् चित्वा तत्र व्याख्यानानि भवन्ति। अस्मिन् वर्षे अस्माभिः विशिष्टाद्वैतवेदान्तं व्याकरणं न्यायः एवं विविधेषु शास्त्रेषु अत्र व्याख्यानानि जातानि। अद्य षष्ठं कुसुमं नाम षष्ठं व्याख्यानं स्वामिनारायणदर्शनविमर्शः इति तद्विषये अत्र विशिष्टं व्याख्यानं भविष्यति। तत्रादौ अत्र ये व्याख्यानं कर्तुं समुपस्थिताः स्वामिस्वरूपदासजी महाराजाः, ते स्वामिनारायणगुरुकुलं यद् राजकोट् नगरे अस्ति ततः अत्र समागतास्सन्ति। तेषां परिचयं स्वागतं च करोतु इति आचार्यं नागराजवर्यं प्रार्थये। डाक्टर् नागराजवर्यः अनुसन्धानप्रकाशनविभागे सहायकाचार्यः। अनुपादानसंभारमभित्तावेव तन्वते जगच्चित्रं नमस्तस्मै कलाश्लाघ्याय शूलिने। नम सम्प्रत्ययमत्र यः सदः समवेतो वर्तते अस्य अभिप्रायो वर्तते स्वामिनारायणदर्शनस्य या काचिदीशद्व्युत्पित्सा समवापनीया इति धिया अत्र वयं सर्वेपि समवेताः। नाम स्वामिनारायणपरम्परया अस्माकं विश्वविद्यालयस्य अत्यन्तं घनिष्ठप्राचीनसम्बन्धः वर्तते। विविधेषु प्रसङ्गेषु विविधसन्दर्भेषु च एतत् परम्परया वयं नैकान् कार्यक्रमान् प्रागपि वयं निरूढवन्तः, सम्प्रति अपि निर्वहामः। सम्प्रति तस्मिन्नेव क्रमे अद्य अस्माकं स्वामिनः स्वरूपदासाः एवं प्रभुचरणदासाः एवं मधुसूदनस्वामिनः हरिकृष्णस्वामिनः इति चत्वारः स्वामिनः तत्र श्रीस्वामिनारायणगुरुकुलराजकोटसंस्थानात् अस्माकं विश्वविद्यालयं सन्निहिताः। प्रियतमानाम् अस्माकं कुलपतीनां मार्गदर्शनेन तेषाम् अनुरोधेन तेषां तत्र सर्वतोमुखीन प्रणाल्या एव एते कार्यक्रमाः अत्र सञ्चाल्यमानास्सन्ति। ह्यः अपि वयं दृष्टवन्तः तत्र गुरुकुलपरम्परायाः विषये कञ्चन व्याख्यानक्रमं ह्यः वयं दृष्टवन्तः। अद्य तस्यैव क्रमस्य द्वितीयं प्रघट्टं वयं पश्यामः तत्र स्वामिनारायणदर्शनविमर्शम् अधिकृत्य। अतः स्वरूपदासस्वामिनः तत्र वेदान्ताचार्याः सन्ति ते स्वयं तत्र राजकोटगुरुकुले तत्र सन्यासिनां यः आश्रमः वर्तते तस्मिन् आश्रमे ते नैकेषां सन्यासिनां तत्र स्वामिनारायणपरम्परायां ये सन्ति तान् वेदान्तशास्त्रे व्युत्पन्नान् सम्यग् विधाय बहूनपि एतावता पाठितवन्तः। ते संस्कृते पुनः गुर्जरभाषायाञ्च तत्र प्रादेशिकसाहित्ये
संस्कृतसाहित्ये च सम्यक् अभिरुचिं वैदुष्यं च ते आकलयन्तस्सन्ति. अस्माकम् अभ्यन्तरे सम्प्रति ते आगत्य स्वामिनारायणदर्शनस्य एकं प्रातिस्विकं मानचित्रम् अस्माकं नेत्रयोस्सन्निकर्षम् उपस्थापयन्तु इति. एवम् एतेषां कार्यक्रमाणां सर्वेषामपि तत्र मार्गदर्शकाः संयोजकाः अस्माकं विश्वविद्यालयस्य श्रेष्ठाः प्रेष्ठाः वरिष्ठाः आचार्याः श्रीमन्तः राघवन्महाभागाः सन्ति. तेषां मार्गदर्शने एते कार्यक्रमाः सुचारुतया तत्र निरूह्यन्ते. अस्माकम् अद्यतनकार्यक्रमस्य अध्यक्षाः तत्र अस्माकं प्रियतमाः आचार्याः ज्योतिर्विदः आत्मज्योतिषा अपि नितान्तं समिद्धाः भवन्ति ते. अस्माकं सर्वेषामपि शीलेन वैदुष्येन सर्वतोमुखेन व्यवहारेण च नितान्तमादर्शभाजो भवन्ति अस्माकम् आचार्याः श्रीमन्तः श्रीपादभट्टमहाभागाः. ते अस्य कार्यक्रमस्य आध्यक्ष्यम् अङ्गीकृत्य एतस्य कार्यक्रमस्य शोभां वर्धितवन्तः. अस्माकं सर्वेषामपि अध्यापकानां छात्राणां तेषाम् अभिभाषणेन च आत्मनः कश्चन काचन निर्वृतिर्जायते इति कथने मम कापि संशीतिर्नास्ति. अतः अद्यतनकार्यक्रमस्य निर्वहणा अग्रिमकार्यक्रमः निरुह्यतामिति अहं संयोजकवरान् संसूच्य मदीयमेतत् लघिष्ठं वचः सम्प्रत्युपसंहरामि. धन्यवादाः भवतां सर्वेषामपि. स्वागतं परिचयञ्च कृतवते डाक्टर् नागराज महोदयाय धन्यवादाः. अधुना विशिष्टं व्याख्यानं कुर्वन्तु इति स्वामिनारायणदर्शनविमर्शः इति विषये आचार्यान् स्वरूपदासजी महाराज वर्यान् सम्प्रार्थये. यदपाङ्गपरिस्पन्दे विश्वमेतद्व्यवस्थितं स्वामिनारायणो श्रीमान् सोऽयं विजयतेतराम् अनन्तकल्याणगुणगणमण्डिताः मेघाण्डोत्पत्तिस्थितिप्रलयकर्तारः सर्वावतारिणः इष्टदेवाः पुरुषोत्तमाः भगवन्तः श्रीस्वामिनारायणः अस्मद्गुरुवर्याः श्रीदेवकृष्णदासजीस्वामिवर्याः अभिमञ्चन् आरूढाः विराजमानः राराज्यमानः प्रभुपरायणाः परमपूज्यः प्रभुचरणस्वामिनः एवम् अस्य विश्वविद्यालयस्य परम आदरणीयाः संकायप्रमुखाः सर्वेपि विद्वद्वर्याः विद्वत् श्रेष्ठाः एवं छात्राश्च सर्वेभ्यः नतीततिः प्रणामः नमस्कारः. आदौ अहं सभाजयामि एतद् विश्वविद्यालयं पुनश्च यतो हि अस्माकं या वैदिकी संस्कृतिरस्ति
तां संस्कृतिं परिरक्षणाय नितान्तं प्रयत्नशीलं वर्तते इदं विश्वविद्यालयम्। एवञ्च ह्यः एव अस्माभिः दृष्टं प्रस्थानद्रविभाष्यम्, इतः एव साक्षात् तस्य प्रस्थानद्रविभाष्यस्य विमोचनं कृतं कुलपतिमहाभागानां करकमलाभ्यामेव तत्कार्यं सम्पन्नम्। अतः पुनश्च वयं तालिकावादनेन अत्र समुपस्थितान् सकल विद्वांसः एवञ्च कुलपतिमहाभागान् सभाजयामः। भूयो भूयोऽपि अभिनन्दनानि, भूयांसि अभिनन्दनानि। अत्र किं स्वामिनारायणदर्शनमिति, प्रायः अस्माकं दर्शनपरम्परायां नैकानि दर्शनानि सन्ति, यथा अद्वैतदर्शनं, रामानुजदर्शनं, भास्करदर्शनं, माध्वदर्शनं, तथैव अचिन्त्यभेदाभेददर्शनं। तत्परम्परायाम् एव स्वामिनारायणदर्शनम् इत्यपि एकम् अपूर्वं दर्शनं वर्तते। तर्हि पूर्वम् अहम् एकं प्रसङ्गं विवृणोमि। ये शङ्कराचार्याः आसन्, तेषां जीवनं कीदृशं स्यात्, तैः साक्षात् स्वेनैव तैः एव प्रस्थानद्रविभाष्यं वरचि। एकदा किं सञ्जातं, भगवत्पादशङ्कराचार्याः ब्रह्मसूत्रभाष्यम् उदरीकृत्य प्रवचनं कारयामासुः। तदानीं साक्षात् व्यासमहर्षयः, नाम व्यासमहर्षिः सभायाम् उपस्थितः। अयं तु षोडशवर्षीयः बालकः शङ्कराचार्यः ब्रह्मसूत्राणां भाष्यम् अयं शङ्कराचार्यः प्रतिपादयामास। तदानीं व्यासमहर्षिः, अयं तु चिरञ्जीवी किल व्यासमहर्षिः, तर्हि व्यासमहर्षिः अचिन्तयत्, अयि भोः अस्य सूत्रस्य अयमर्थः इति मयापि न ज्ञातम्, इदानीमेव मया ज्ञायते अहो अस्य सूत्रस्य अयमेव अर्थः इति। परम् अयं तु षोडशवर्षीयः बालः, तर्हि व्यासमहर्षिः व्यचिन्तयत् अहो इदानीं तु आयुषः समाप्तिर्स्यात्, तर्हि किं कुर्मः। तर्हि पुनश्च तत्र षोडशवर्षः प्रदेयाः इति व्यासमहर्षिः व्यचिन्तयत्। एवञ्च भगवत्पादशङ्कराचार्यः केवलं 32 वर्षः एव आयुः, परं सम्पूर्णभारतदेशे बौद्धदर्शनं दूरीकृत्य वैदिकमतं, नाम तत्र आस्तिकमतं प्रस्थापयामास। तादृश इयं भव्यपरम्परा वर्तते अस्य दर्शनस्य। तत्परम्परायामेव 18 शताब्द्यां भगवन्तः श्रीस्वामिनारायणाः एव प्रकटयामासुः। एवं तैः स्वामिनारायणदर्शनं इति प्रस्थापितम्। तर्हि आदौ अहं व्याख्यामि किमिदं स्वामिनारायणदर्शनं, स्वामिनारायणदर्शनस्य का परिभाषा अस्ति। अत्र स्वामिनारायणदर्शनं नाम स्वामिनारायणशब्दः वर्तते। अत्र कति शब्दाः सन्ति स्वामिनारायण इत्यत्र? शब्दद्वयं वर्तते, एकः स्वामी, अपरश्च वर्तते नारायणः, इति शब्दद्वयम्। स्वामीशब्दस्य को अर्थः? स्वम् अस्य अस्ति इति स्वामी। स्वं नाम ऐश्वर्यं, सामर्थ्यं, शक्तिः। कीदृशं सामर्थ्यं, कीदृशम् ऐश्वर्यं? चिदचिदनियमनैश्वर्यं। तादृशम् ऐश्वर्यम् अस्य अस्ति इत्युच्यते स्वामी, नाम नियन्तृत्वम्। आङ्ग्लभाषायाम् उच्यते कण्ट्रोल्, पावर्।
तादृशं नियमनैश्वर्यं यत्र वर्तते सः स्वामी, स्वामी शब्दवाच्यः। एवञ्च नारायण शब्दवाच्यः कः? नारायण शब्दस्य को अर्थः? नरः क्षयः यस्य सः नरः। अत्र बहुव्रीहि समासः वर्तते। नराणां समूहः इति नारम्, नारे अयमं, यस्य सः इति नारायणः, अन्तर्यामितया अयनम्, अयनं नाम गमनं, प्रवेशः, नाम अन्तर्यामितया यस्य प्रवेशः वर्तते सः उच्यते नारायणः। तत्र बहूनि श्रुतिवचांसि सन्ति, यः आत्मनि तिष्ठन् आत्मनमन्तरो गमयति सत आत्मा अन्तर्याम्यं मृदः अन्तः प्रविष्टशास्ता जनानां सर्वात्मा, तादृश बहूनि श्रुतिवचांसि सन्ति। अतः स्वामीशब्दवाच्यः नियामकः, एवञ्च नारायणशब्दवाच्यः अन्तर्यामी। परम् उभाभ्यां शब्दाभ्यां वाच्यः कः इति प्रश्नः। अत्र पूर्वम् अस्माभिः ज्ञातव्यं पदं चतुर्विधं वर्तते, भवन्तः प्रायः जानन्ति एव, वैयाकरणः साहित्यिकः सर्वेपि। पदं चतुर्विधं वर्तते, यौगिकं, रूढं, योगरूढं, चतुर्थः यौगिकरूढमिति। यौगिकं नाम उच्यते अवयवशक्त्या यौगिकशब्दः निष्पन्नः, रूढः नाम समुदायशक्त्या, एवञ्च यौगिकरूढः नाम समुदायशक्त्या अवयवशक्त्या च। अत्र स्वामिनारायणशब्दः वर्तते उभयथा प्रतिपादयितुं शक्यते, समुदायशक्त्या तथैव अवयवशक्त्यापि। अत्र अवयवशक्त्या स्वामीशब्दवाच्यः कः? सर्वनियामकः। नारायणशब्दवाच्यः कः? सर्वान्तर्यामि। परं समुदायशक्त्या स्वामिनारायणशब्दवाच्यः कः इति प्रश्नः। मम रूढितः स्वामिनारायणशब्दवाच्यः कः इति चेत्, रूढितः स्वामिनारायणशब्दवाच्यः अयमेव वर्तते कः? यः 200 वर्षेभ्यः पूर्वं प्रकटीबभूव अस्यां धरायाम्, एवञ्च तस्य जन्म अभवत् छप्पय्याप्रान्तः, नाम छप्पय्याप्रान्तं नाम अयोध्यासमीपे एव, अत्र लघुग्रामः वर्तते छप्पय्याग्रामः, तत्र यस्य जन्म अभवत् सः स्वामिनारायणः, नाम सः साक्षात् पुरुषोत्तमः नारायणः। एवञ्च पुराणेषु अपि तत् प्रमाणवचांसि दरीदृश्यन्ते, यथा स्कन्दपुराणे वासुदेवमहात्म्ये नारदः एवञ्च भगवान् एवं नारदः द्वयोः संवादः वर्तते, तस्मिन् संवादे अवतारणां निरूपणं वर्तते, नाम कलिकाले केषाम् अवतरणं भवति, तर्हि आदौ भगवतः बुद्धस्य अवतरणं, तदनु एव साक्षात् श्लोकद्वयं वर्तते, धर्मदेवात् तदा भक्तात् अहं नारायणो मुनिः, जनिष्ये कौशले देशे साम भूमोऽहि सामवो द्विजः, मुनिशापान्दुतां प्राप्तान् ऋषिस्तात् तथोद्भवं, ततो वीतासुरेभ्योऽहं सद्धर्मं स्थापयन् न च। नाम धर्मदेवात् तथा भक्तात्, भगवतः स्वामीनारायणस्य पितुः नाम वर्तते धर्मदेवः, जनिष्ये कौशलदेश, कौशलदेशः नाम तत्र अयोध्याप्रान्तः छप्पय्याप्रान्तं तदुच्यते कौशलदेशः, एवं जनिष्ये कौशलदेशे भूमौ सामवो द्विजः, भगवतः तत्र सः तु द्विजः ब्राह्मणः, परं सामवेदि ब्राह्मणः। तर्हि अवतारनिरूपकाः अपि श्लोकाः तत्र स्कन्दपुराणे वर्तन्ते। अतः अयं स्वामिनारायणः छप्पय्यापुरे एव तस्य जन्म अभवत्, तत्र 11 वर्षपर्यन्तं नैकानि चरित्राणि कृतानि, एवं गृहं तत्याज तदनु भगवान् श्रीस्वामिनारायणः समग्रभारतदेशे विचचार, एवं गुर्जरप्रान्ते आगत्य स्वामिनारायणसम्प्रदायं नाम उद्धवसम्प्रदायं तत्र प्रस्थापयामास। भविष्यत्काल अयं सम्प्रदायः स्वामिनारायणसम्प्रदायः इति नाम्ना सुप्रसिद्धः। कुतः इति चेत्, भगवतः नवनामानि सन्ति, नवनामानि आसन्, अस्माकमपि सा कदाचित्
बहु बहूनि नामानि सन्ति, नाम वर्तते, उपनाम वर्तते, बहूनि नामानि सम्भवेयुः। तत्रापि भगवतः नवनामानि आसन्, तद् अहं प्रणिवच्मि इतः कानिच तानि नवनामानि इति। तत्र उच्यते हरिः, कृष्णः, हरिकृष्णः नामत्रयं, तदनु सर्जुदासः, नीलकण्ठः एवं घनश्यामः, सहजानन्दः, न्यालकरणः, अन्तिमः स्वामीनारायणः इति नवनामानि सन्ति। तेषु नवनामसु अन्यतमः स्वामीनारायणः। अतः स्वामीनारायणः इति नाम सुप्रसिद्धं जातम्। अतः स्वामीनारायणशब्दवाच्यः अयं पुरुषोत्तमः नारायणः एव रूढ्यापि ज्ञातुं शक्यते। अतः स्वामीनारायण भगवता श्रीस्वामीनारायणेन एव इदं दर्शनं प्रोक्तम्। अतः स्वामीनारायणदर्शनम् इति अस्य दर्शनस्य नामाभिधानं वर्तते। पुनश्च अस्य दर्शनस्य मतं किमस्ति इति चेत्, स्वयं स्वामीनारायणभगवान् स्वरचितशिक्षापत्रिग्रन्थे स्वमतम् उज्जुघोष, मतं विशिष्टाद्वैतं मे गोलोको धाम चेप्सितम्। नाम अस्माकं मतं किमस्ति, मतं मे किमस्ति इति चेत्, विशिष्टाद्वैतमेव मतं मे अस्ति। विशिष्टाद्वैतशब्दस्य को अर्थः? न द्वयोः, द्वयोः भावः इति द्विता, द्विता एव द्वैतं, न द्वैतमिति अद्वैतं, विशिष्टञ्च इदम् अद्वैतमिति विशिष्टाद्वैतम्। नाम साक्षात् विशिष्टाद्वैतसम्प्रदाये तत्त्वं तु अद्वैतमेव, अतः वयमपि अद्वैतिनः एव, अद्वैतिनः एव। तत्र भगवत्पादशङ्कराचार्याणाम् एव अनुगामिनः अद्वैतिनः एव। परम् अद्वैतं नाम परमात्मा। कीदृशम् अद्वैतम् इति चेत्, विशिष्ट अद्वैतिनः, चिद् अचिद् इति उभयतत्त्वविशिष्टं परब्रह्मतत्त्वमेव इत्यर्थः। तद्विशिष्टाद्वैतसम्प्रदायस्य इयमेव परिभाषा वर्तते, मुख्यपरिभाषा, चिदचिदविशिष्टं तत्त्वं, चिदचिदविशिष्टं परब्रह्मतत्त्वमेव। एवम् अस्माकं परम्परायां, गुरुपरम्परायामेव साक्षात् रामानुजाचार्यः आगच्छन्ति। भगवतः श्रीस्वामीनारायणस्य गुरुः वर्तते रामानन्दस्वामी, एवं रामानन्दस्वामिनः गुरुः वर्तते रामानुजाचार्यः। स्वप्ने एव भगवत्पाद रामानुजाचार्यः दीक्षयामास रामानन्दस्वामिनः। अतः तत् परम्परायाम् एव, नाम अस्माकं परम्परायामेव साक्षात् रामानुजाचार्यः आगच्छति। अतः विशिष्टाद्वैतमतं स्वीकृतं। तथापि क्वचन क्वचन भेदः समुपलभ्यते, यथा द्वैताद्वैतमतं वर्तते निम्बार्कचार्यस्य भेदाभेदमतं, तथैव भास्करस्यापि, यादवप्रकाशस्यापि, तथापि त्रयाणां मते क्वचन भेदः समुपलभ्यते। तथैव अत्रापि अतीवसूक्ष्मः भेदः वर्तते। नाम अस्माकं सम्प्रदाये मतत्रयं, तत्त्वत्रयं पञ्चभेदाश्चाङ्गीक्रियन्ते। तत्त्वत्रयं पञ्चभेदाः, तत् कथम् अहं प्रणिवच्मि? प्रायः अस्माकं या सनातनपरम्परा वर्तते, तत्परम्परायां तत्त्वत्रयं तु सर्वैः अङ्गीकृतं, चित्तत्वम्, अचित्तत्वं, परब्रह्मतत्त्वं, नाम परमात्मा, ईश्वरः। तथैव अस्माभिः अपि अङ्गीकृतं, चित्तत्वम्, अचित्तत्वम्, एवं च परमात्मतत्त्वम्। परं तावत् अस्माभिः तत्त्वत्रयं पञ्चभेदाश्चाङ्गीकृताः। के च ते पञ्चभेदाः इति चेत्, चित्तत्वे एव पुनश्च भेदत्रयं, चित् नाम चैतन्यं। चित्तत्वे भेदत्रयं वर्तते, एकः जीवः, द्वितीयः वर्तते ईश्वरः, तृतीयः वर्तते ब्रह्म, नाम अक्षरब्रह्म इति भेदत्रयं। चित्तत्वे भेदत्रयं, जीवः, ईश्वरः, ब्रह्म, अक्षरब्रह्म इति भेदत्रयं।
अचित्तत्वम् एवञ्च परमात्मतत्वम् आहत्य पञ्चभेदाः इत्युच्यन्ते अतः तत्त्वत्रयं परं पञ्चभेदाः तत्र अचित्तत्वं नाम मायातत्वं तद्विषये अहं न अत्यधिकं प्रणिपच्छामि यतोहि समेषां सिद्धान्ते अचित्तत्वं तु समानमेव परमहेयमेव परमत्याज्यमेव मायातत्वमेव यतोहि समेषां कृते बन्धनकारितत्वमेव इदं वर्तते साधु भगवतः माया तत्र माया मायाशब्दस्य को अर्थः भवन्तः जानन्ति वा माया तत्र मा मा नाम न निषेधः या नाम या याति गमनं प्रापणं तत्र तर्हि भगवतः पार्श्वे अस्माकं गमनं सम्भवति यतो हि वयं तु जीवाः परं यः या प्रतिबन्धकत्वेन आगच्छति मानव प्रतिबन्धकमेव किल सा एव माया इत्युच्यते माया नाम मनसि मे एकः प्रसङ्गः स्मर्यते अहं कथयामि इतः एकदा किं सञ्जातं भगवान् श्रीकृष्णः एवञ्च अर्जुनः द्वयोर्मध्ये संवादः सञ्जातः अर्जुनः उवाच भोः भगवन् भवतः माया कीदृशी अहं मायायाः स्वरूपं ज्ञातुमिच्छामि तर्हि मायास्वरूपम् एकवारं प्रदर्शय भगवान् उवाच अयि भोः मायास्वरूपं तु न ज्ञातव्यं तत्तु हेयं त्याज्यं भोः तथापि अर्जुनः उवाच भोः भगवन् यत्किमपि कुरु मायास्वरूपम् एकवारं प्रदर्शय भगवान् उवाच तथास्तु भोः यदा कदाचन अहं प्रदर्शयामि तदानीं भगवान् श्रीकृष्णः एवञ्च अर्जुनः इमौ द्वौ द्वारिकायां तत्र द्वारिकातीर्थः गुर्जरप्रान्ते वर्तते किल पुरी एवं द्वारिका तीर्थद्वयं रामेश्वरम् एवम् उपरि बद्रीनाथ नाम तथैव द्वारिकायाम् इमौ द्वौ स्नातुमेव आगतवन्तौ समुद्रे तर्हि प्रथमं भगवान् उवाच अर्जुनम् इदानीं भवान् एव तत्र निमज्जयतु अहं संख्यागणनं करोमि एकः नाम एकनिमेषः निमेषद्वयं निमेषत्रयं तथैव संख्यागणनम् अहं करोमि नाम कियत्कालपर्यन्तं भवान् तत्र समुद्रे एव अन्तः स्थातुं शक्नोति अहं संख्यागणनं करोमि अर्जुनः उवाच आम् अस्तु तर्हि अर्जुनेन निमज्जनं कृतं तत्र अन्तः सः गतः कुत्र तल वितल अतल सुतल रसातल पाताल सप्तमः अन्तिमः लोकः पाताललोकः तत्र अर्जुनः गतः तत्र गत्वा विवाहः अर्जुनेन कृतः एवं सुचारुकन्यापि प्राप्ता पुत्रद्वयं वा पुत्रत्रयं सञ्जातं संसारः तत्र सञ्जातः अतीव सम्यक् रूपेण संसारः चलति परं तस्य भार्या तु मृता सञ्जाता अर्जुनः अतीव दुःखी एवञ्च सोऽपि दिवङ्गतः अर्जुनः पुनः द्वितीयं जन्म प्राप्तवान् तस्मिन्नेव पाताललोके पुनश्च विवाहं कृतवान् पुनश्च सा भार्या मृतवती चित्तायां सा भार्या स्थापितवती एवञ्च अर्जुनः हठादेव तत्र गन्तुम् इच्छुकः परं जनाः एनम् अर्जुनं गृहीतवन्तः इत्थं द्वितीयं जन्म अपि जातं पुनश्च तृतीयजन्म आगतः तर्हि तृतीयजन्म अपि तथैव सञ्जातम् अत्र तदनु अर्जुनः द्वारिकायां समुद्रे पुनः आगतवान् उत्थाय तत्र आगतवान् एवञ्च भगवता संख्यागणना कृता एकनिमेषः निमेषद्वयं निमेषत्रयमेव सञ्जातम् अर्जुनः पुनः तत्र आगतवान् बहिः आगतवान् एवञ्च नाम निमेषत्रयमेव सञ्जातं तत्र जन्मत्रयं सञ्जातम् अर्जुनः सर्वं सस्मार अहो केवलं निमेषत्रयं जन्मत्रयं तर्हि भगवान् उवाच
भोहो इयमेव मे माया केवलं त्रिषु निमेषेषु एव जन्मप्रियं संजातम् इयमेव माया इदमेव मायायाः स्वरूपं वर्तते एवं चित्तत्वे भेदत्रयं वर्तते एकः जीवः द्वितीयः ईश्वरः तृतीयः ब्रह्म नाम अक्षरब्रह्म येषु त्रिषु कः भेदः तदहम् इदानीं प्रणिवच्मि यतो हि अयं भेदः तु नूतनभेदः प्रायः भवद्भिः प्रथमवारमेव श्रुतमिति मन्ये अस्माकं सम्प्रदाये अयं भेदः वर्ण्यते एवञ्च भागवतादिपुराणेषु अयं भेदः वर्तते क्वचन क्वचन शास्त्रेषु अयं भेदः समुपलभ्यते जीवः ईश्वरः ब्रह्म तत्र आङ्ग्लभाषायाम् उच्यते गुड् बेटर् बेस्ट् एवं संस्कृतभाषायामपि उच्यते श्रेष्ठः तदनु श्रेष्ठतरः एवञ्च श्रेष्ठतमः तथैव अत्रापि इमे त्रयः तु चेतनविशेषः एव परं जीवः वर्तते श्रेष्ठः ईश्वरः वर्तते श्रेष्ठतमः एवम् अक्षरब्रह्म वर्तते श्रेष्ठतमः तर्हि जीवः नाम श्रेष्ठः जीवस्य का परिभाषा भवन्तः जानन्ति एव रुत्सोऽणु सूक्ष्मश्चिद्रूपो ज्ञातव्याप्याखिलान्तमं ज्ञानशक्त्या स्थितो जीवो ज्ञेयोच्छेद्यादिलक्षणः यथा सकलसिद्धान्ते नाम विशिष्टाद्वैतसम्प्रदाये जीवस्य या परिकल्पना कृता सैव परिकल्पना अस्माकं सम्प्रदायेऽपि न कश्चन भेदः तद्विषये ईश्वरः कः तदहम् इदानीं प्रणिवच्मि ईश्वरकोटौ केषां समावेशः कश्च ईश्वरः ईश्वरः नाम ब्रह्माण्डाभिमाने जीवविशेषः यथा अस्य शरीरस्य अधिष्ठाता जीवः कः अहमेव तथैव अस्य चराचरस्य अखिलस्य ब्रह्माण्डस्य अभिमाने जीवः कः कश्चन जीवविशेषः कश्चन जीवविशेषः स्यादेव यः जीवविशेषः सः एव ईश्वरः नाम ब्रह्माण्डाभिमानी जीवः एव ईश्वरशब्देन अभिलप्यः शास्त्रेषु उच्यते वैश्वानरः विराटपुरुषः वैराजपुरुषः विराट् इति बहूनि नामानि सन्ति यथा अद्वैतसम्प्रदायेपि वेदान्तसारे तत्र व्यलेखि इदं स्थूलप्रपञ्चं वर्तते तद् समष्टि एवं व्यष्टि इति भेदद्वयं वर्तते किल समष्टि व्यष्टि व्यष्टि नाम अस्मत्शरीरम् समष्टि नाम अखिलब्रह्माण्डमेव अखिलब्रह्माण्डः एव समष्टिशब्देन उच्यते तर्हि समष्टिपहितचैतन्यम् एव अत्र ईश्वरः तत्र वा साक्षात् व्यलेखि समष्टिपहितचैतन्यं विराट् वैश्वानरः इति शब्देन उच्यते वेदान्तसारे एव अयं शब्दः आगतः तर्हि तत् यः वैश्वानरः विराटपुरुषः वैराजनारायणः सः एव ईश्वरः अस्माकं सम्प्रदाये नाम कश्चन जीवविशेषः एव परन्तु सामर्थ्ययुक्तः जीवविशेषः एव तस्यैव गणना क्रियते ईश्वरकोटौ एवञ्च तृतीयं वर्तते अक्षरब्रह्म इति तर्हि अक्षरब्रह्मशब्देन किम् उच्यते इति चेत् श्रेष्ठतमः कश्चन जीवविशेषः यथा जीवे भेदत्रयं वर्तते बद्धः मुक्तः नित्यः इति विशिष्टाद्वैतसम्प्रदाये तत्र भेदत्रयं समुपलभ्यते यतीन्द्रमद्दीपिकायामेव सम्यक् तत्र वर्णितं बद्धः मुक्तः नित्यः वयं सर्वेपि बद्धाः अतः मायया बद्धाः एव वयं सर्वे मुक्ताः नाम संसारबन्धनत्यक्ताः इमे मुक्ताः एवं नित्यः नाम कदापि अनाघातसंसारः नित्यः यथा लक्ष्मी वर्तते एवञ्च गरुडः शेषनारायणः ते सर्वेपि नित्यः एव तादृशः बहवः नित्यः परं तेषु एकः अन्यतमः नित्यः सः किं करोति यदा ईश्वरः सङ्कल्पयति आदौ सृष्ट्यादौ एकोऽहं बहुस्यां प्रजायेय तदानीम् ईश्वरः यः सङ्कल्पयति एकोऽहं बहुस्यां प्रजायेय तदानीं सहायं करोति यः
सः एव अनन्यः नित्यः एकः नित्यः भगवतः किङ्करः नित्यकिङ्करः सः उच्यते अक्षरब्रह्मशब्देन उच्यते नाम अक्षरब्रह्म एकमेव अस्माकं सिद्धान्ते अक्षरब्रह्मणः एकत्वमेव अङ्गीक्रियते भगवतः नित्यनिरन्तरसेवायामेव रममाणमिदमस्ति परम् अक्षरब्रह्मणः एकत्वे अक्षरब्रह्मणः एकत्वं तथापि रूपद्वयं वर्तते एकं वर्तते मूर्तिमत् अक्षरब्रह्म अपरं वर्तते अमूर्तम् अक्षरब्रह्म इति मूर्तिमत् अक्षरब्रह्म नाम भगवत्सेवायां यः रममाणः सदा सर्वदा तदुच्यते मूर्तिमत् अक्षरब्रह्म इति एवम् अमूर्तम् अक्षरं नाम किं भगवद्धामविशेषः एव अमूर्तम् अक्षरमित्युच्यते भगवद्धाम्नि नाम ये च मुक्ताः भगवद्धाम्नि गच्छन्ति किल ते यत्र भगवद्धाम्नि वयं सर्वेपि मरणान्तरं गच्छामः गमिष्यामः तद् अक्षरब्रह्मणः अमूर्तं रूपमित्युच्यते इति भेदद्वयं वर्तते अतः त्रयः भेदाः जीवः ईश्वरः एवञ्च अक्षरब्रह्म इति पञ्चमः भेदः वर्तते ईश्वर परमात्मा परब्रह्म तद्विषये सर्वेपि प्रायः जानन्ति एव यतोहि परब्रह्मणः तत्र परब्रह्मविषये समेषां सिद्धान्ते समानमान्यता एव एवम् अस्माकं सम्प्रदाये मुक्तिमीमांसा का इति अन्ते अहं तद् विवरणं कृत्वा प्रवचनं मे तत्र समापयामि यतोहि सर्वेपि मुक्तिकामः एव प्रायः इति मन्ये तत्र एकस्मिन् वर्गे किं सञ्जातम् एकः अध्यापकः पृष्टवान् भोः छात्रः विश्वविद्यालये बहवः घण्टनादः जातः भवन्ति प्रतिदिनं यदा व्याकरणवर्गस्य साहित्यस्य वेदान्तशास्त्रस्य ज्योतिषशास्त्रस्य तर्हि भवतां कृते रुचिकरः घण्टनादः कः एकः वक्ति व्याकरणशास्त्रस्य अपरः वक्ति साहित्यशास्त्रस्य सर्वेपि छात्राः भिन्नभिन्नतया उत्तरं तत्र वदन्ति परम् एकः अभूतपूर्वः छात्रः सः उत्थाय वक्ति अरे गुरुजी गुरुजी एकः घण्टनादः सर्वेभ्यः रोचते सः कः अन्तिमः अवकाशस्य घण्टनादः सर्वेभ्यः रुचिकरः एव सर्वेभ्यः रोचते भवतां कृतेपि रुचिकरः एव प्रायः सर्वेपि तत्रैव तत्र पश्यन्ति अहो कदा अयं स्वामीवर्यः समापयति इति मुक्तिकामः सर्वेपि तर्हि इतः अस्माल्लोकात् मुक्तिः प्राप्तव्या अस्माभिः इति अस्माकम् अन्तिमम् उद्देश्यं वर्तते तर्हि अस्माकं स्वामिनारायणसम्प्रदाये केयं मुक्तिमीमांसा इति चेत् मुक्तिमीमांसायां वस्तुद्वयं वर्तते एकं मुक्तिस्वरूपम् अपरञ्च मुक्तिसाधनमिति स्वरूपं साधनं द्वयोर्मध्ये कः भेदः भवतां सर्वेषां पार्श्वे जङ्गमदूरभाषा वर्तते वा सर्वेषां पार्श्वे तर्हि एकवारं गृहीत्वा उपरि करोतु कर्तव्यम् अस्ति चेत् तर्हि अहमपि द्रष्टुं समर्थः तत्र कीदृशः जङ्गमदूरभाषा रेडमी वर्तते वा एप्पल् वर्तते ऐफोन् वर्तते किं वर्तते हा वर्तते भवतु भोः तत्र जङ्गमदूरभाषस्य स्वरूपं भिन्नं साधनं भिन्नम् अस्ति वा स्वरूपं किमस्ति यथा ऐफोन् वर्तते चेत् तस्य स्वरूपं किम् अस्ति अहं सम्यक् न जाने तत्र यत्किमपि जाने तद्वच्मि यतोहि तद्विषयम् अस्माकं नास्ति अतः ऐफोन् तस्य स्वरूपं किमस्ति एप्पल् कम्पनी वर्तते एवञ्च तत्र तादृशं जी बी वर्तते एवं हार्ड् डिस्क् वर्तते तत्सर्वं वर्तते किल तत् स्वरूपम् इत्युच्यते परं साधनं किमस्ति जङ्गमदूरभाषस्य इति चेत् धनं विना धनम् अवाप्तुं शक्यते वा नास्ति स्कीम् वर्तते चेत् तर्हि अन्यं भवतु भोः
परं विनाधनं प्राप्तुं न शक्यते किल तथैव मुक्तिमीमांसायामपि द्वयं वर्तते मुक्तिस्वरूपं मुक्तिसाधनमिति मुक्तिस्वरूपं किमस्ति अस्माकं संप्रदाये मुक्तिस्वरूपं नाम मरणान्तरम् अस्माभिः यत् कर्तव्यं तदुच्यते मुक्तिस्वरूपं मुक्तिसाधनं नाम इदानीं यत् कर्तव्यं तदुच्यते मुक्तिसाधनं तर्हि मुक्तिस्वरूपं किम् इति चेत् तत्र ब्रह्मात्मना कृष्णसेवामुक्तिश्चगम्यताम् भगवतः धाम्नि गत्वा धामविशेषं प्राप्य भगवतः नित्यनिरन्तरसेवायाम् आसक्तिः एव सेवाकरणमेव अस्माकं संप्रदाय मुक्तिः इत्युच्यते तत्र श्रीमद्भागवते अपि उक्तं किल सालोक्यसाष्टिसामीप्यं सारूप्येकत्वमभूत दीयमानं न गृह्णन्ति मत्स्यवन् विना मत्स्यवनं जनाः चतुर्धा मुक्तिरपि नेच्छति भगवतः सेवां विना चतुर्धा मुक्तिरपि नेच्छति अयं मुक्तः अतः सेवायामेव आसक्तिः नाम सेवाकरणमेव अस्माकं सम्प्रदाये मुक्तिः तदेव मुक्तिस्वरूपम् एवम् अपरं मुक्तिसाधनं किमस्ति इति चेत् मुक्तिसाधनविषये तत्र अतीवमीमांसा कृता अस्माकं सम्प्रदाये परम् अहं क्रोडीकरणन्यायेन संक्षिप्तरूपेण प्रणिवचमि साधनचतुष्टय साधारणोपायविशिष्ट प्रपत्यात्मक असाधारणसाधनोपाय असाधारणोपायविशिष्ट प्रसन्नभूतः नारायणः एव मुक्तिसाधनमिति तत्र विवृणोमि साधनचतुष्टयविशिष्ट साधारणोपायः नाम साधनचतुष्टयं किमस्ति धर्मः भक्तिः ज्ञानं वैराग्यञ्च इति साधनचतुष्टयम् अद्वैतसम्प्रदायेपि साधनचतुष्टयं प्रोक्तं किल तथैव अस्माकं सम्प्रदायेपि तदेव साधनचतुष्टयं धर्मः भक्तिः ज्ञानं वैराग्यञ्च तत् साधारणोपायः साधनचतुष्टयविशिष्ट असाधारणसाधनं किं भक्ति प्रपत्ति प्रपत्यात्मक असाधारणसाधनविशिष्ट तदुच्यते प्रपत्तिः शरणागतिः तद्विशिष्टप्रसन्नभूतः नारायणः एव मोक्षोपायः नाम तेन नारायणः प्रसन्नभूतो भवति तेन अस्माकं मोक्षो भवति अतः मुख्योपायः मुख्यं साधनं किं नारायणः एव मुख्यं साधनं विशिष्टाद्वैतसम्प्रदायस्य अयमेव हार्दः उपेयोऽपि सः एव उपायोऽपि सः एव उपेयः तु परमात्मा उपायः अपि सः एव सः कः परमात्मा परं कीदृशः परमात्मा यतो हि विशिष्टाद्वैतिनः किल प्रसन्नभूतः नारायणः एव प्रसन्नोपायः नाम प्रसन्नभूतः नारायणः एव मुक्त्योपायः परं परमात्मनः प्रसन्नता केन साधनेन इति चेत् प्रपत्या शरणागत्या शरणागतिः प्रबला केन साधनेन इति चेत् भक्त्या भक्तेः परिरक्षणं केन साधनेन धर्मेण ज्ञानेन वैराग्येण च इति अतः धर्मेण ज्ञानेन वैराग्येण भक्तिः सबला भवति एवञ्च तेन किं भवति प्रपत्तिः प्रबला भवति प्रपत्या किं भवति नारायणः प्रसन्नभूतो भवति तेन प्रसन्नभूतेन नारायणेन मोक्षः अवाप्यते इति सिद्धम् अतः सेयं मुक्तिमीमांसा अस्माकं सम्प्रदायस्य वर्तते तर्हि अहम् इदानीं मुक्तिकामो भविष्यामि भवतु कोऽपि क्लेशः मास्तु भोः तत्र स्वामिनारायणतत्त्वमीमांसायां बहूनि तत्र वर्तते मतमीमांसा वर्तते परम् इदानीं किञ्चिदेव तत्र लवलेशः एव इदानीं मया प्रस्तुतः इतश्चाग्रे यदि यस्य कस्यचन छात्रस्य इच्छा वर्तते मीमांसा वर्तते तद् ज्ञातुमेव तद् अहं पुनश्च आन्लैन् माध्यमेन यदा कदाचन पाठयामि अतः अतीवरमणीया मीमांसा वर्तते मुक्तिप्रायिणी एव इयं मीमांसा वर्तते
एवं गुर्जरप्रान्ते तु वयं सर्वेपि साधवः तत्र सोमनाथ संस्कृत यूनिवर्सिटी वर्तते किल तत्रैव प्रायः बहवः साधवः तत्र स्वामीनारायण वेदान्तम् उररीकृत्य एव परीक्षां दद्मः एवं च उत्तीर्णः अपि वयं सर्वेपि भवेम तर्हि अन्ते भगवतः श्री वेङ्कटेश भगवतः चरणाम्बुजे एव प्रार्थयामः वयं सर्वेपि शनैः शनैः अस्मिन् राजपथि संस्कृतराजपथि अस्माकं तत्र वर्धनं शनैः शनैः भवतु इति भगवतः चरणाम्बुजे प्रार्थनां कृत्वा अहं विरमामि नमामि च अस्तु नमस्ते जय स्वामीनारायण। एतावत् कालपर्यन्तं स्वामीनारायण दर्शन विषये अस्मान् उद्बोधितवन्तः स्वामी स्वरूपानन्दजी महाराज वर्याः कानि तत्त्वानि सन्ति के भेदाः मुक्तेः स्वरूपं किं मुक्तिसाधनं किम् इत्यादिकं तैः बहु सम्यक् विवृतं तेभ्यः विश्वविद्यालयपक्षतः धन्यवादान् समर्पयामि। अधुना कार्यक्रमस्य अस्य अध्यक्षवर्यान् शैक्षणिक विश्वविद्यालयस्य शैक्षणिकसङ्कायप्रमुखान् आचार्यान् श्रीपादभट्टवर्यान् प्रार्थये अध्यक्षबणितये। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं मन्दे परमानन्दमाधवं। परमादरणीयाः अद्यतनकार्यक्रमस्य मुख्यवक्तारः स्वामी स्वरूपदास् जी महाराज महोदयः, परमपूज्याः प्रभुशरणस्वामिनः एवं गुजरात देशात् स्वामीनारायणसंस्थातः ये समागतास्सन्ति पूज्याः श्रीचरणाः, अस्माकं विश्वविद्यालयस्य तत्तच्छात्रनिष्णाताः विद्वांसः एवं प्रियांसश्छात्राः, वस्तुतस्तु अस्यां गोष्ठ्याम् आध्यक्षं वोढुं न मयि सामर्थ्यं विद्यते, किन्तु आदरणीयानां कुलपतीनाम् आदेशानुरोधेन भवतां पुरतः अत्र समुपस्थितोऽस्मि। भवन्तः जानन्ति सर्वेषामपि भारतीयदर्शनानाम् आस्तिकानां परमं चरमं च लक्ष्यं मोक्ष एव अस्ति। यथा एभिः विद्वद्वरेभिः स्वामिपादैः उक्तं, तेषामपि तत्र स्वामिनारायणसम्प्रदाये परमं चरमं च लक्ष्यं मोक्ष एव अस्ति इति। एतैः स्वामिचरणैः एतदपि उद्घुष्टं, यद्यपि वयमपि शङ्कराचार्याणाम् अनुयायिनः स्मः, तथापि अस्माकम् आचार्येषु रामानुजाचार्याः अपि अन्यतमाः भवन्ति इति। अनन्तरम् अन्योपि तैः विषयः उक्तः, अस्माकं मुक्तिः इत्युक्ते नारायणस्य सान्निध्यं, तस्य सेवा अपि लक्ष्यम् अस्ति। कदाचित् द्वैतस्यापि वासना अस्ति वा इति मम सन्देहः प्रायशः। तर्हि एतत्त्वम् अत्यन्तं विलक्षणं विद्यते, तर्हि एतादृशविलक्षणतत्त्वस्य विशिष्टस्य परिचयम् अस्माकं कृते एतैः सम्यक् अत्र प्रतिपादितं। तेभ्यः स्वामिचरणेभ्यः अस्माकं विश्वविद्यालयपक्षतः हार्दं कार्तज्ञं निवेदयामि। अत्र गतदिने अस्माभिः एतेषां संस्थया सह MOU कृतं, तदा मया भणितं कदाचित् अस्माकं विश्वविद्यालये, तत्र इदानीं तु UGC द्वारा एतद् उद्घोषमानम् अस्ति, तत्र किम् आन्लैन् द्वारा अपि कक्षाः तत्र किञ्चित् पठनीयं छात्रैः इति। तर्हि कदाचित् अस्माकं छात्रेषु ये केचित् स्वामिनारायणतत्त्वं ज्ञातुम् इच्छन्ति चेत् कदाचित् ते तः आन्लैन् द्वारा पाठयेयुः, तेन उभयोः आवयोः संस्थयोः सम्बन्धोऽपि पठिष्ठः अस्ति। भवन्तः जानन्ति एतया संस्थया संस्कृतस्य विशिष्य शास्त्रस्य अध्ययन अध्यापनार्थं संरक्षणार्थञ्च विशिष्टः कार्यक्रमः एतैः क्रियमाणः विद्यते। तत्र बह्व्यः संस्थाः विद्यासंस्थाः सन्ति, अनन्तरं
अखिलभारतीय तत्र स्पर्धा भवति वाक्प्रतियोगिता तत्र शलाकापरीक्षा चाल्यते तत्र शलाकायाः सुवर्णशलाकायाः व्यवस्थां प्रतिवर्षम् एतेषां तत्र संस्थया एव क्रियमाणः अस्ति एतत् सामान्यं कार्यं नास्ति एवं तादृशाः आचार्याः तत्संस्थातः अत्र समागताः इत्युक्ते अस्माकं परमं भागधेयम् एतेषां व्याख्यानविषये मया वक्तुं सामर्थ्यं नास्ति भवन्तः एव प्रमाणं तदर्थम् एतेभ्यः पुनः धन्यवादम् अहं वितनोमि एवमेव अत्र उपस्थितेभ्यः सर्वेभ्यः मम अपि वचनं श्रुतवद्भ्यः भवद्भ्यः अपि मदीयं कार्तज्ञं निवेद्य विरमामि विस्तरात् नमस्कारः एवं तत्र आचार्याः राघवन्महोदयः ते तु विशिष्टाद्वैतवेदान्तिनः सन्ति तेपि अत्र समुपस्थिताः अस्माभिः सह इति अस्माकं परमं भागधेयं नमस्कारः अत्र अद्य स्वामिनारायणदर्शनविमर्शः इत्यस्मिन् विषये उत्तमं व्याख्यानं समभूत् सुदूरात् राजकोट्तः सर्वे सन्यासिनः अत्र समुपस्थिताः अतः वेदिकायां ये उपस्थिताः स्वामिस्वरूपदासजी महाराजाः तेषां सम्माननं कुर्वन्तु इति अस्माकं विश्वविद्यालयस्य शैक्षणिकसङ्कायप्रमुखान् एवमेव आचार्यान् राघवन्महोदयाञ्च सम्प्रार्थये धन्यवादाः एवमेव अपरे आचार्याः अत्र सन्यासिनः समुपस्थिताः प्रभुचरणदास् महाराज महोदयः तेषामपि सम्माननं कुर्वन्तु इति सम्प्रार्थना एतेषाम् आचार्याणां व्याख्यानेन एतेषाम् अत्र समुपस्थित्या च विश्वविद्यालयोऽयं धन्यः इति वयं तादृशं सन्तोषम् अनुभवामः अस्माकं शैक्षणिकसङ्कायप्रमुखान् निवेदये हरिकृष्णस्वामिनः ये तत्र राजकोट्तः समुपस्थिताः तेषां फलप्रदानेन सभाजनं कुर्वन्तु इति कृपया वेदिकामागत्य स्वीकुर्वन्तु इति प्रार्थये एवमेव आचार्याः मधुसूदनस्वामिमहाशयाः कृपया वेदिकामागच्छन्तु तेभ्यः अपि फलप्रदानेन सभाजनं कुर्वन्ति आचार्याः अधुना कार्यक्रमस्य अस्य वन्दनार्पणं करोतु इति डाक्टर् पङ्कजकुमारव्यासमहोदयं सम्प्रार्थये डाक्टर् पङ्कजव्यासमहोदयः व्याकरणविभागे उपाचार्यः अस्य पट्टाभिरामशास्त्रीव्याख्यानमालायाः संयोजकश्च
श्रीगुरुभ्यो नमः। शेष विभूषण मीडे शेषाशेषार्थलाभाय दातुं सकलमभीष्टं फलमीष्टे कृपादृष्टिः। अद्य तावत् महतः प्रमोदस्य अयं विषयः यत् स्वामीनारायण दर्शनविषये किञ्चित् तत्त्वम् अस्माभिः यदज्ञातमासीत् तद्विषये किञ्चित् ज्ञातं वर्तते। स्थूलतया परिचयः प्राप्तः। इतः परं विशेषेण जिज्ञासा येषां वर्तते तेषां जिज्ञासा शमनमपि भविष्यति इति। एतदर्थम् अस्माकं प्रार्थनाम् अङ्गीकृत्य सुदूरात् गुर्जरप्रदेशात् राजकोट् संस्था यत्र वर्तते स्वामिनारायणगुरुकुल राजकोट् संस्थानमिति ततः समागतास्सन्ति प्रभुचरणस्वामिनः स्वरूपदासजी स्वामीजी महाराज मधुसूदनस्वामिनः अनन्तरं हरे कृष्णस्वामिनः एते चत्वारः तत्र समागताः। तत्र मुख्यवक्तृतया तत् स्वरूपदासजी महाराजेन विषय उपस्थापनं कृतम्। अतः तेषां कृते अस्माकं व्याख्यानमालापक्षतः विश्वविद्यालयपक्षतः सर्वेषां छात्राणां पक्षतश्च धन्यवादान् समर्पयामि। एवमेव तेषां प्रेरणास्वरूपाः भवन्ति प्रभुचरणस्वामिनः महाराजाः, तेषां कृतेपि अस्माकं सर्वेषां पक्षतः धन्यवादान् समर्पयामि। अन्यौ यौ द्वौ स्वामिनौ वर्तते मधुसूदनस्वामीजी महाराज अनन्तरं हरिकृष्णस्वामीजी महाराज अनन्तरम् इतोपि द्वौ स्वामिनौ अत्रत्यौ समागतौ वर्तेते, सर्वेषामपि युगपदेव धन्यवादान् समर्पयामि। तदनु वस्तुतः कार्यक्रमस्य अस्य प्रेरकाः अस्माकं प्रियतमकुलपतयः भवन्ति जी एस् आर् कृष्णमूर्तिवर्याः। कार्यवशात् नाम तत्र अवश्यम् अपरिहार्यकार्यवशात् तैः ग्रामान्तरं प्रति गन्तव्यम् आपतितम् इति हेतोः ते अत्र उपस्थिताः न सन्ति, परन्तु तेषां प्रेरणया एव अयं कार्यक्रमः सम्पन्नः इति हेतोः तेषां कृतेपि हार्दान् धन्यवादानहं समर्पयामि। तथैव अत्र विराजन्ते अस्माकं शैक्षिकसङ्कायप्रमुखाः आचार्यश्रीपादभट्टवर्याः, एवमेव विशिष्टाद्वैतविभागस्य अध्यक्षाः श्रीराघवन्महोदयाः, अन्यविभागीय आचार्याः, तत्तत् विभागस्य अध्यक्षाः, प्राध्यापकाः, छात्राः, प्रेक्षकाः प्रत्यक्षरूपेण, यतोहि अस्य तावत् अस्माभिः लैव् प्रसारणमपि क्रियते, अतः अप्रत्यक्षतयापि प्रत्यक्षं ये कुर्वन्ति तेषां कृते सर्वेषां प्रेक्षकाणां कृतेपि अस्माकं पक्षतः धन्यवादान् समर्पयामि। एवमेव अत्र ध्वनियन्त्रस्य यैः व्यवस्थापनं कृतं तद्विनापि कार्यं न चलति एतदपि अस्माकं साधनं, यतोहि अस्माकं वाचः कथं तत्र अन्यत्र प्रेषणं भवेत् सम्प्रेषणं भवेत् इति, तदर्थम् एते अनन्तरं चैतन्महाशयः अत्र वर्तते अस्माकं सर्वदा, अस्माकं यः कार्यक्रमः भवति तस्य लैव् प्रसारणम् इत्यादिकं दूरदर्शनमाध्यमेन सर्वमपि सः एव संयोजयति। सुजिनीमहोदया तत्र मुख्या वर्तते, सा नेपथ्ये स्थित्वा एतत् सर्वं कार्यं सञ्चालयति। अतः एतेभ्यः सर्वेभ्यः एवं श्रीकान्तः इति फ़ोटोग्राफ़र् अस्माकं छायाचित्र ग्राहकः वर्तते, अन्ये च ये अध्यापकाः, अत एव सर्वेषां नाम प्रत्यक्षरूपेण येषामत्र योगदानमस्ति अमुष्मिन् कार्यक्रमे सर्वेषामपि धन्यवादान् समर्प्य विरमामि विस्तरात्। धन्यवादाः। राष्ट्रीयसंस्कृतविश्वविद्यालयस्य उभौ आचार्यौ अत्र वेदिकायां स्तः इति वयं जानीमः। तेषां सभाजनं कुर्वन्ति राजकोट् स्वामिनारायणगुरुकुलपक्षतः। कृपया आगत्य सभाजनं कुर्वन्तु इति प्रार्थये। अयं हारः अत्यन्तं विशिष्टः।
साक्षात् तिलादेव अयं निर्मितः इति हारस्य अत्यन्तं वैशिष्ट्यं वयं द्रष्टुं शक्नुमः। अधुना शान्तिमन्त्रेण कार्यक्रमस्य समाप्तिः भवति। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। सर्वेभ्यः धन्यवादाः।